ओम श्री गुरुभ्यो नमः। हरि ओम। प्राक्कक्रायां तत्र लिङ्गर्थः लिङ्ग नाम तादृश लिङ्पदनिरूपितशक्यतावच्छेदिका विषयिता भवति। विषयिता विशेषः एव शक्यतावच्छेदकः भवति। सा च विषयिता इच्छात्वव्याप्या भवति इति कृत्वा तत्र अलौकिके धर्मेऽपि इच्छात्वं प्रकल्पयामः इत्युक्तम्। पुनः इच्छात्वमपि आत्मनिष्ठत्वव्याप्यमस्ति इति कृत्वा तर्हि अलौकिकधर्मस्य आत्मत्वव्यवहारः लोके नास्ति। अन्यत्र अलौकिकधर्मस्य इति न तादृशलिङ्गपदस्य आत्मत्वव्यवहारः नास्ति इति कृत्वा तत्र तादृशपरमात्मानमप्यङ्गीकृत्य ईश्वरमप्यङ्गीकृत्य उपनिषदादिगम्यः यः ईश्वरः तम् ईश्वरमङ्गीकृत्य तदीय इच्छा एव तत्र लिङ्गर्थः भवतु इत्येवं विचारः प्रदर्शितः आसीत्। तत्र इदानीं व्याख्यानम्। उक्तार्थे अपरितुष्यन्नाह यदित्विति। पूर्वम् उक्तः यः अर्थः कः इच्छात्वस्य अथवा विषयिताविशेषस्य इच्छात्वव्याप्यत्वम् इति यः अर्थः तावन्मात्रेण परितोषो नास्ति इति यदि तु इत्यारब्धम्। आत्मनिष्ठत्वव्याप्यत्वमेवेति। इच्छात्वस्य आत्मनि शब्दे च स्वीकारात् पूर्वत्र व्यापकत्वमुक्तं प्रकृते तु तद्व्याप्यत्वमिति भेदः। इच्छात्वस्य आत्मगत इच्छायामपि वर्तते एवञ्च शब्दे अपि स्वीक्रियते इत्येव। आत्मनि नाम आत्मनि इच्छात्वस्य इति न, तत्र आत्मगत इच्छायामपि वर्तते एवञ्च शब्देपि तादृशशब्दवृत्ति अलौकिकधर्मेपि इच्छात्वं तत्र स्वीकृतमस्ति इति स्वीकारात् पूर्वं व्यापकत्वम् उक्तम्। तादृश प्रकृते च तद्व्याप्यत्वम् इति आत्मनिष्ठत्वव्याप्यत्वम् उच्यते। आत्मनिष्ठत्वस्य व्याप्यत्वं पूर्वमुक्तम्, इदानीम् आत्मनिष्ठत्वस्य व्यापकत्वम् उच्यते इति। आत्मनि शब्दे इत्यत्र शमः भवति। इच्छात्वस्य आत्मनि नाम आत्मवृत्ति इच्छायाम् इच्छात्वस्य स्वीकारात्, शब्दवृत्ति अलौकिके धर्मे इच्छात्वस्य च स्वीकारात् पूर्वत्र व्यापकत्वम् उक्तम्। आत्मनिष्ठत्वम् आत्मगत इच्छायामस्ति। तत्र किं एतत् तत्रापि इच्छात्वं वर्तते। तत्र एवं यत्र आत्मनिष्ठत्वं नास्ति तत्रापि इदानीम् अलौकिकधर्मे इच्छात्वमस्ति इत्येवम् इच्छात्वस्य व्यापकत्वम् इत्येवम्। परन्तु एवं व्यापकत्वमिति न लेख्यं, व्याप्यव्यापकभावो नास्ति। अत्र इच्छात्वं नास्ति, ज्ञानादिषु इच्छात्वं नास्ति, परन्तु आत्मनिष्ठत्वमस्ति। एवम् अतः अत्रापि व्याप्यव्यापकभावः स्वरसतः न घटते। अभिप्रायः अवधारितः। तत्र इच्छात्वस्य आत्मनिष्ठत्वं प्रति व्यापकत्वं पूर्वमुक्तं। यतोहि इच्छात्वम् आत्मगत इच्छायामपि स्वीकृतं, शब्दवृत्ति अलौकिकधर्मेपि इच्छात्वं पूर्वम् अङ्गीकृतं। तस्मात् इच्छात्वम् आत्मनिष्ठत्वापेक्षया व्यापकम्, आत्मनिष्ठत्वं च इच्छायामेव अस्ति, अलौकिके धर्मे नास्ति इति अत्र एतैः उच्यमानमस्ति। परन्तु इच्छात्वं यदि व्यापकं तर्हि इच्छात्वस्य एवं स्थितिः। तत्र इच्छात्वाभावाधिकरणे आत्मनिष्ठत्वं नापेक्षते। तत्र इदानीम् इच्छात्वाभावाधिकरणे ज्ञानेपि आत्मनिष्ठत्वमस्ति। इच्छात्वाभावाधिकरण अधिकरणीभूतायां कृतावपि आत्मनिष्ठत्वमस्ति इति कृत्वा
इच्छात्वम् आत्मनिष्ठत्वं प्रति व्यापकम् इति वक्तुं न शक्यते। हम्म। अस्तु, तावदपि प्रकृते तु तद्व्याप्यत्वमिति भेदः। इदानीं तु व्याप्यत्वमादाय विचारः क्रियते। आत्मनिष्ठत्वव्याप्यत्वम् इच्छात्वस्य अपेक्षते इत्येवम्। तर्हि यत्र यत्र इच्छात्वं तत्र तत्र आत्मनिष्ठत्वम् अपेक्षते इति भावः इत्येवं स्वीकृत्य अत्र तर्हि इदानीं कः आशयः भवति इति चेत् प्रकृते आत्मनिष्ठत्वरूपं व्यापकम् अत्र अलौकिके धर्मे नास्ति। आत्मनिष्ठत्वरूपं व्यापकम् अलौकिके धर्मे नास्ति इति कृत्वा तत्र भवता इच्छात्वमपि स्वीकर्तुं न शक्यते। इच्छात्वम् एव यदि नास्ति तर्हि तादृश इच्छात्वव्याप्यविषयितापि न भवति इत्येवं लिङ्ग् वर्तते। तत्र शक्यतावच्छेदकं नास्ति इत्येवं रूपेण आपादनं क्रियमाणमस्ति इति। आग्रहः इति तस्य चेतनधर्मत्वं न्याय्यमिति भावः। इच्छायाः चेतनधर्मत्वमस्ति, शब्दः चेतनो नास्ति, अतः एवम् आग्रहः। श्रौते इति श्रौतात्मशब्दप्रयोगाभावेन श्रुतिभव आत्मशब्दप्रयोगाभावेन इत्यर्थः। श्रुतौ तावत् आत्मशब्दप्रयोगः शब्दे न दृश्यते इत्येवम्। श्रुतिभवः नाम श्रुतौ दृश्यमानः, श्रुतौ विद्यमानः इत्येवम् अर्थः। ईश्वरे इवेति अयं व्यतिरेके दृष्टान्तः अस्ति। ईश्वरे इव आत्मत्वाङ्गीकारे मानाभव। ईश्वरे आत्मत्वाङ्गीकारे यथा प्रमाणमस्ति तद्वदत्र प्रमाणं नास्ति इत्यर्थः। ईश्वरे आत्मत्वाङ्गीकारे परमात्मा एवञ्च ईश्वरः इत्यादि उपनिषदादि दृश्यते, शब्दः दृश्यते, तद्वदत्र नास्ति इत्येवं व्यतिरेके दृष्टान्तः अस्ति। ईश्वरे श्रुतिभव आत्मशब्दप्रयोगात् तत्र इच्छासत्त्वेपि शब्दे लिङ्गादौ तादृशात्मशब्दस्य प्रयोगाभावेन तत्र इच्छास्वीकारो नोचितः न उचितः इति भावः। ईश्वरे तत्र श्रुतिभव आत्मशब्दप्रयोगः अस्ति। श्रुतौ तावत् आत्मा इदमेक एवाग्र आसीत् इत्यादिषु स्थलेषु ईश्वरः एव तत्र अभिप्रेतः अस्ति। अनन्तरम् अतः तत्र आत्मनिष्ठत्वम् इच्छायां वक्तुं शक्यते इति कृत्वा तत्र इच्छा अङ्गीकर्तुं शक्यते। शब्दे लिङ्गादौ तत्र आत्मशब्दस्य प्रयोगो नास्ति, वेदादौ न दृश्यते, लोकव्यवहारेऽपि नास्ति इति कृत्वा तत्र इच्छास्वीकारो नोचितः इति भावः। ईश्वराङ्गीकारस्य मीमांसकमतबाह्यत्वेऽपि नैयायिकमतनिराकरणाय ईश्वरमप्यङ्गीकुर्मः इत्याशयनः उपनिषदादिप्रमाणगम्यमिति। मीमांसकमते तथा ईश्वराङ्गीकारः तथा नास्ति चेदपि नैयायिकानां मतं निराकर्तव्यम्। अस्तु, तर्हि भवद्रीत्या भवतां मते ईश्वरः अस्ति, अहमपि तथैव स्वीकरोमि। तुष्यतु दुर्जनन्यायस्थले यथा निरूप्यते तदा भवन्मते ईश्वरसिद्धः, अस्तु मन्मतेऽपि उपनिषदाद्युक्तत्वात् ईश्वरसिद्धः। तर्हि उभयोः मते सिद्धः यः ईश्वरः तदीय इच्छामादाय वदामः, किमर्थम् इष्टसाधनत्वं इति भवान् वदति इत्येवम्। ईश्वरमप्यङ्गीकुर्मः इत्याशयनः उपनिषदादिप्रमाणगम्यमिति। ईश्वरमपीत्यपि शब्देन तदङ्गीकारस्य अगतिकगतित्वं स्फुरयति। ईश्वरमप्यङ्गीकृत्य वस्तुतः अस्माकं नेष्यते, परन्तु भवदीयं मतं खण्डनीयमस्ति, तर्हि भवन्मततौल्यं सम्पाद्य मया एवं स्वीक्रियते इत्येवम् अभिप्रायः। तत्र स्वारस्यं नास्ति। इदानीं ते नैयायिकाः किम् आक्षेपेयुः, भवद्भिः अलौकिकः धर्मः अतिरिक्तः कल्पनीयः स्यात् इत्येवम्। अतः उच्यते अस्तु ईश्वरं स्वीकुर्मः, स च कल्पनीयः इति नास्ति, उपनिषदादिप्रमाणेन सः लभ्यः एव अस्ति। भवन्मतेऽपि सिद्धः, मन्मतेऽपि सिद्धः, प्रमाणमस्ति इति कृत्वा तर्हि तदीय इच्छा सापि प्रमाणसिद्धा अस्ति। तर्हि तदादायैव वदामः इष्टसाधनत्वादिकं मास्तु इत्येवम् अर्थः। तदिच्छैव ईश्वर नित्येच्छा एव, ईश्वरस्य या नित्येच्छा सा एव तदाकारिका यागेयं प्रवर्ततमित्याकारिका। तदिच्छैव तत्तदाकारिका इत्यस्ति, यागेयं प्रवर्ततामित्याद्याकारिका स्वीक्रियते।
लक्षणाजन्यशाब्दबुद्धित्वावच्छिन्नं प्रति कारणभूतं तात्पर्यमपि ईश्वरेच्छारूपमेव इत्याह तात्पर्यरूपा च। तत्र लक्षणाजन्यशाब्दबोधं प्रति तात्पर्यज्ञानम् अपेक्षते, अन्यथा लक्षणस्वीकरणं न सम्भवति इति पूर्वं दृष्टम्। तत्र विशिष्ट अलौकिकधर्मः एव तात्पर्यम् इत्येवं पूर्वम् उक्तमासीत्। परन्तु इदानीं तादृश अपेक्षा नास्ति, ईश्वरीय इच्छा एव तत्र तात्पर्यमित्यपि वक्तुं शक्यते, अनुगमः भवति। वक्तुः इच्छा इति न भवति। इदानीं वक्तुः इत्यंशस्त्यक्तव्यः, इच्छात्वेन अनुगमस्तु सम्भवति। लोके वक्तुः इच्छा भवति, वेदे तु ईश्वरस्य इच्छा भवति, इच्छात्वेन इच्छा तात्पर्यम् इत्येवं तत्र स्वीकार्यं भवति इति। एवञ्च लोकवेदसाधारण्येन तात्पर्यज्ञानस्य कारणत्वं सिद्ध्यति इति भावः। लोके वेदे च, लोके वक्तुः इच्छा, वेदे च ईश्वरस्य इच्छा, वक्तुः ईश्वरस्य इत्यंशः यदि निष्कास्यते, इच्छात्वेन इच्छा इत्येवं तात्पर्यज्ञानस्य शाब्द नाम लक्षणादिजन्यशाब्दबोधं प्रति इच्छात्वेन इच्छाविषयकज्ञानं। लोके वस्तुतः वक्तुः इच्छा ग्राह्य, वैदिके तु ईश्वरस्य इच्छा उन्नेया भवति इत्येवं तात्पर्यज्ञानं कारणमित्यनुगमः वक्तुं शक्यते सुलभतया। नन्वेवं यागादौ प्रवृत्तिं प्रति इच्छायाः एव प्रयोजकत्वात् वेदस्थलिङ्गा प्रवर्तितो हन्यते इत्यादि व्यवहार अनुपपत्तिः। इदानीं यागादिषु याज्ञिकानां या प्रवृत्तिरस्ति, तर्हि तद् भवदुक्तरीत्या तादृशप्रवृत्तौ ईश्वरेच्छायाः प्रयोजकत्वं स्यात्। यतोहि प्रवृत्ति अनुकूल तादृश प्रवृत्तिजनक अथवा प्रवृत्त्यनुकूल ज्ञानविशेष विषयीभूताया इच्छा तदाश्रयत्वं प्रवर्तकत्वं। तर्हि प्रवृत्त्यनुकूलज्ञानविशेषः प्रवर्तनाज्ञानविशेषः, तादृश विषयीभूताया इच्छा प्रवर्तन, तदाश्रयत्वम् ईश्वरस्य अस्ति इत्येवम्। अतः इच्छायाः प्रयोजकत्वमस्ति, एवञ्च इच्छायाः प्रयोजकत्वमस्ति, एवञ्च ईश्वरस्यापि प्रवर्तकत्वम् अस्ति। प्रयोजकत्वं मया पूर्वमुक्तं स्यात्, क्षन्तव्यः। तादृशप्रवृत्तिप्रयोजकज्ञानविशेषविषयीभूत इच्छा आश्रयत्वं प्रवर्तकत्वं, तादृशप्रवर्तकत्वम् ईश्वरस्य स्यात्, प्रयोजकत्वम् इच्छायाः इत्येवमस्ति। परन्तु लोके व्यवहारः कथं भवति? वेदस्थलिङ्गा प्रवर्तितो हन्यजे इत्यादि व्यवहारः अस्ति। यस्माद् वेदे उक्तं तस्मादहम् अनुतिष्ठामि इत्येवं व्यवहारः अस्ति। तर्हि वेदः एव प्रवर्तकः इत्येवं व्यवहारः। तेन लिङ्गादेरेव प्रयोजकत्वलाभात् इदं भवन्मते इदानीम् उपपादयितुं न शक्यते किल इति जिज्ञासायामः। वेदस्थलिङ्गादिनेति, वेदस्थलिङ्गादिना प्रेरितो हन्यजे इत्यादि व्यवहारस्तु तादृशेच्छायाः वेदस्थलिङ्गादिबोध्यत्वात् उपपद्यते, गौणतया नयः इत्येवम्। एवञ्च इष्टसाधनत्वं लिङ्गर्थः इति परमतम् अनुपादेयमेव इत्येवम्। तत्रापि गौणत्वं कथमिति प्राक्कक्षायाम् अस्माभिः दृष्टमस्ति। तादृश इच्छा नाम प्रवृत्तिप्रयोजकज्ञानविशेषविषयीभूत इच्छा बोधकत्वम् अस्मिन् पदे अस्ति इति कृत्वा, लिङ्गादिषु पदेषु अस्ति इति कृत्वा तादृश इच्छा बोधकत्वादेव प्रवर्तकत्वव्यवहारः इत्येवम् अपि तत्र वक्तुं शक्यते इत्येवम्। एवञ्च इष्टसाधनत्वं लिङ्गार्थः इति परमतम् अनुपादेयमेव। इष्टसाधनत्वं लिङ्गार्थः इत्यादि मास्तु एव, गत्यभावे ईश्वरोऽप्यङ्गीकुर्मः इति भावः। तदेतन् मनसि कृत्य सर्वथा नेष्टसाधनत्वादिकं विध्यर्थः इति। एवम् इत्येवम् अत्र पक्षः निरूपितः। इदानीं चतुर्थः पक्षः, शक्यतावच्छेदकविचारे चतुर्थः पक्षः निरूप्यते। इच्छासामान्यस्य लिङ्गर्थत्वम्। वस्तुतस्तु इच्छात्वं जातिरेव लिङ्गादिशक्यतावच्छेदिका लाघवात्।
विशेषलाभः पूर्ववत् वेदे तु अलौकिकप्रेरणायां लक्षणा अन्यत् सर्वं पूर्ववत् इत्यपि वक्तुं शक्यम्। वस्तुतस्तु इति चतुर्थः पक्षः। नाम प्रथमतः अतिप्रसक्तं व्यापारत्वं सखण्डोपाधिरूपं प्रवृत्तिप्रयोजक तादृश ज्ञानविशेष तत्र प्रवृत्त्यनुकूलव्यापारत्वमित्येवमासीत् पूर्वं। तादृशसखण्डः धर्मः अतिप्रसक्तः एव लिङ्गादिशक्यतावच्छेदकः इत्येवम् उक्तं। तत्र विशेषलाभः संसर्गविशेषलाभः इत्यादि निरूपणं कृतं। द्वितीयपक्षे तु अनतिप्रसक्तः व्यापारत्वरूपः अखण्डोपाधिः शक्यतावच्छेदकः भवतु इत्येवं निरूपितं। तृतीयपक्षे तु विषयिताविशेषः एव अस्माभिः स्वीक्रियते इत्येवं निरूपितमासीत्। विषयिताविशेषः इति शक्यतावच्छेदिका भवति विषयिताविशेषः इच्छावृत्तिविषयिताविशेषः। अस्मिन् पक्षे एव तत्र अवान्तरविचारः अपि महान् कृतः अस्ति। तर्हि विषयितायाः इच्छात्वव्याप्यत्वं चेत् अस्तु अलौकिकधर्मस्य इच्छात्वं स्वीकुर्मः। एवञ्च इच्छात्वस्य आत्मनिष्ठत्वव्याप्यत्वमेव इत्याग्रहश्चेत् तर्हि ईश्वरीय इच्छामादाय वयं समन्वयं कुर्मः इत्येवम् उक्तम्। इदानीं चतुर्थः पक्षः। वस्तुतस्तु इच्छात्वं जातिरेव लिङ्गादिशक्यतावच्छेदिका इति भवतु लाघवात्। अन्यथा अखण्डोपाधिरूपं प्रथमपक्षे तु गौरवं स्पष्टमेव सखण्डोपाधिरूपमासीत्। द्वितीयपक्षे च अखण्डोपाधि पदार्थः कल्पनीयः इति यद्यपि तत्र प्रमाणमस्ति विजातीयप्रवृत्तिप्रयोजकताच्छेदकतया सिद्ध्यति इत्यादि वक्तुं शक्यते। परन्तु तथा अतिरिक्तादि धर्मकल्पना इत्याद्यपेक्षया प्रसिद्धां जातिमादा एव वक्तुं शक्यते। विषयिताविशेषः इत्युच्यते चेदपि तस्मिन्नपि पक्षे गौरवं भवति पूर्वं यथा तत्र निरूपितम्। इदानीम् ईश्वराद्यङ्गीकरणम् इति आत्मनिष्ठत्वम् इत्यादि व्याप्यत्वम् इत्यादि श्रमः अस्ति इति कृत्वा तदपि मास्तु। किञ्च तत्र अपसिद्धान्तोऽपि भवति। ईश्वर अङ्गीकरणम् इत्यादिकं नास्ति। तुष्यतु दुर्जनन्यायेन अन्यथापि पूर्वमुक्तं। वस्तुतः ईश्वराङ्गीकारः इष्यते एव, यतोहि व्याकरणाधिकरणवार्तिके तथा निरूपणं दृश्यते। परन्तु सामान्यतः इदानीं लोक किमस्ति मीमांसकाः निरीश्वरवादिनः इत्येवं। तस्मात् तद् अपि मास्तु इत्येवं। किञ्च अननुगमः ईषद्भवति। पूर्वं वक्तुः इच्छा नाम लोके तावत् यः वक्ता गामानय इति यः वक्ता अस्ति तस्य इच्छा एव प्रवर्तना। अत्र तु वक्ता नास्ति, वेदस्य नित्यत्वम् अस्ति, परन्तु ईश्वरीय इच्छा यः वक्ता नास्ति तस्य इच्छा प्रवर्तना इत्येवं किञ्चित् ग्राह्यं पूर्वस्मिन् इति ईषत् गौरवमस्ति। नाम अननुगमः अस्ति। किञ्च विषयिता इति स्वरूपसम्बन्धविशेषः अस्ति। जात्यखण्डोपाधि भिन्नः अस्ति विषयिताविशेषः। केनचित् रूपेण भानमपेक्षते इति पुनः गौरवं शक्यतावच्छेदक तावच्छेदकमपि किञ्चित् तत्र वक्तव्यं भवति। तदपेक्षया इच्छात्वं जातिरेव भवतु इत्येवं लाघवमस्ति। इच्छात्वं जातिरेव लिङ्गादिपदशक्यतावच्छेदिका लाघवात्। अननुगमोऽपि नास्ति इदानीम्। अनन्तरं पूर्वं विषयितविशेषस्य जातेः स्वरूपतः अपि भानं सम्भवति इति कृत्वा एवमुच्यते। विशेषलाभः पूर्वत्। इच्छात्वं इदानीं मम सुखं भवतु इति इच्छायामप्यस्ति। तादृशी इच्छा अपि तत्र बुध्येत इति चेत् न तत्र इच्छाविशेषः अवधारयितुं शक्यते। कथं यागविषयिककृतिविषयत्वम् अस्ति इति कृत्वा यागेयं प्रवर्ततामित्याकारकत्वम् इच्छायाः अस्ति इति वक्तुं समभिव्याहारादेव विशेषलाभः सुलभतया उपपादयितुं शक्यते इत्येव। यथा प्रथमपक्षे विशेषलाभः उक्तः तद् तस्मिन्नपि पक्षे विशेषलाभः उन्नेयो भवति इत्येवम्। वेदे तु अलौकिकप्रेरणायां लक्षण। तर्हि इदानीं वेदे कथमुच्यते कस्य इच्छा ईश्वरीय इच्छा चेत् पूर्वस्मिन् पक्षे एव गच्छति, पक्षान्तरं
न भवति किल इत्येवं चेत् तत्र अलौकिकप्रेरणायां लक्षण अलौकिकप्रेरणा अत्रापि इयम् अलौकिका प्रेरणा किन्निष्ठा इति तु नोक्तं ग्रन्थकारेण अतः अलौकिकप्रेरणा इत्यनेन ईश्वरीय इच्छा इत्यपि स्वीकर्तुं शक्यते यतोहि लौकिकप्रेरणा नाम अस्मदीय अनुभूयमान इच्छा ईश्वरीय इच्छा तथा अनुभवे नायाति श्रुत्यादिप्रमाणगम्या अस्ति तथा अलौकिकप्रेरणा अथवा शब्दवृत्तिः धर्मः तादृशशब्दवृत्तिधर्मे लक्षणा स्वीक्रियते अलौकिकप्रेरणा इति अलौकिकः धर्मः अलौकिकः धर्मः एव अलौकिकप्रेरणा इति ग्रन्थकारेण उक्तं स्यात् अथवा ईश्वरीय इच्छा एव अलौकिकप्रेरणा इत्यनेन कदाचित् उक्ता स्यात् उभयथापि शक्यते वक्तुम् ईश्वराङ्गीकारः इष्यते इति अभिप्रायेण मया तथा अन्यत् सर्वं पूर्ववत् इत्यपि वक्तुं शक्यम् अत्र वैदिकस्थले लक्षण सर्वं पूर्वं यथा अस्ति तद्वदेव अत्र निरूपयितुं शक्यते नाम कः अर्थः पूर्वं तत्र एतत् तात्पर्यज्ञानं लक्षणादिजन्य शाब्दबोधं प्रति तात्पर्यज्ञानं कारणम् इति यद्वक्तव्यं तत्रापि इच्छात्वम् इति एवं वक्तुं शक्यते एवञ्च प्रवृत्तिप्रयोजकतावच्छेदकत्वमपि इच्छात्वम् इत्येवम् इदानीम् अनुगमः भवति शक्यतावच्छेदकमपि इच्छात्वम् आहत्य त्रितयस्य अवच्छेदकं नाम त्रितयनिरूपित त्रितयावच्छेदकम् इति वक्तुं शक्यते लक्षणादिजन्यशाब्दबोधनिरूपित कारणतावच्छेदकम् इच्छात्वं प्रवृत्तिप्रयोजकतावच्छेदकमपि इच्छात्वं लिङ्गादिपदशक्यतावच्छेदकमपि इच्छात्वम् इत्येवं पूर्वं यद्यत् तत्र निरूपितं तद्वद अत्रापि अस्माभिरनुसन्धातुं शक्यते इत्येवम् अत्र इतोपि इत्येवम् अत्र चिन्तयितुं शक्यते अस्मिन्नपि पक्षे विशेषलाभस्थले यत् पूर्वं निरूपितं तदपि नाम आकारविशेषलाभः आत्मनिष्ठत्वलाभः आत्मन आप्तनिष्ठत्वलाभः तुल्यवित्तिवेद्यता इत्यादि ये अंशाः पूर्वं निरूपिताः तत्सर्वमत्र अस्माभिः द्रष्टुं शक्यते इत्यभिप्रायः एतच्च सर्वं लोकवेदसाधारण्येन लिङ्गादिपदशक्यतावच्छेदकस्य एकस्य प्रतिपिपादयिषया उपन्यस्तम् लोकवेदसाधारण्येन लिङ्गादिपदशक्यतावच्छेदकस्य एकस्य प्रतिपिपादयिषया उपन्यस्तम् नाम अखण्ड सखण्डव्यापारत्वं लोकवेदसाधारणम् अखण्डोपाधिरूपं व्यापारत्वं लोकवेदसाधारणमस्ति विषयिताविशेषः लोकवेदसाधारणः अस्ति इत्येवम् अतः पूर्वं ये त्रयः पक्षाः निरूपिताः ते लोकवेदसाधारण्येन लिङ्गादिपदशक्यतावच्छेदकं भवतु यदि भिन्नेन भिन्नेन किञ्चित् रूपेण स्वीक्रियते वैदिकस्थले निर्वाहो न भवति ये एव लौकिकाः शब्दाः ते एव वैदिकाः इत्येवमस्ति अतः वैदिकस्थले निर्वाहो न भवति इति कृत्वा एवं लोकवेदसाधारण्येन शक्यतावच्छेदकं निर्वक्तव्यम् इत्याशयेन पूर्वं त्रयः पक्षाः निरूपिताः तादृशप्रतिपिपादयिषय प्रतिपादयितुम् इष्टमस्ति प्रतिपादयितुम् इष्टमस्ति इति कृत्वा पूर्वं त्रयः पक्षाः उपन्यस्ताः परन्तु ऐकरूप्यं मास्तु श्रमः नास्ति वस्तुतस्तु नैकरूप्यं लिङ्गर्थस्य किन्तु भिन्नार्थकत्वमेव इत्याह वस्तुतस्थिति अपेक्षा नास्ति अत्र लक्षणयापि कार्यं वक्तुं शक्यते इत्येव अभिप्रायः अस्ति इच्छात्वं जातिविशेषः इति इच्छात्वं जातिरेव लोके लिङ्गादीनाम् इच्छा एव शक्यार्थः लोके इच्छा एव शक्यार्थो भवति इच्छात्वं जातिविशेषस्तदवच्छेदकः व्यापारसामान्यमित्युच्यतां व्यापारविशेषः द्वितीयपक्षो वा भवतु विषयिताविशेषः इति वा भवतु लोके तावत् इच्छा एव शक्यार्थः त्रिष्वपि पक्षेषु लोके तादृश अतिप्रसक्तव्यापारत्वाश्रयः इच्छा खण्डोपाधिरूपव्यापारत्वाश्रयः इच्छा अनन्तरं विषयिताविशेष आश्रयः इच्छा लोके त्रिष्वपि पक्षेषु तथैव आसीत् अतः लोके लिङ्गादीनाम् इच्छैव शक्यार्थः भवतु इच्छात्वं एतत् शक्यतावच्छेदकं लाघवात् जातेः एकत्वात् शक्यतावच्छेदकत्वस्वीकारे लाघवम् एकत्वदम रूपतः भासते इत्यपि लाघवमस्ति
पूर्वम् अखण्डोपाधिपक्षेऽपि स्वरूपतः भानमासीत् परन्तु तत्र अखण्डोपाधिपदार्थः कल्पनीयः इति गौरवमस्ति। अत्र तु इच्छात्वजातिः सिद्धा एव अस्ति। प्रथमतृतीयपक्षयोः गौरवं स्पष्टमेव। जात्यखण्डोपाधिरूपभिन्नमस्ति, केनचित् रूपेण भानं वक्तव्यम्। इच्छात्वस्य तु स्वरूपतः भानं भवति इत्येवं लाघवम्। अन्यथा व्यापारत्वादेः अतिप्रसक्तस्य तत्त्वे गौरवमिति भावः। प्रथमस्थले व्यापारत्वम् अतिप्रसक्तम्, विषयिताविशेषोऽप्यतिप्रसक्तः, अतः विशेष इत्यादि किञ्चित् वक्तव्यमापन्नम्। द्वितीये अनतिप्रसक्तः इत्यादि आसीत् चेदपि स्वरूपतः अपि भासते इति चेदपि कल्पनीयं, सः पदार्थः कल्पनीयः इत्यादि गौरवम् आसीत् इत्येवम् अस्ति। अत्र तादृशदोषः अस्मिन् पक्षे नास्ति इत्येवम्। विशेषलाभः इच्छायाः अयमत्र प्रवर्तताम् इत्याकारकत्वस्य स्वविषयक ज्ञानजन्येत्यादि संसर्गविशेषस्य च लाभः। विशेषलाभः इच्छायाः कीदृशः विशेषः इत्युच्यते? यमत्र प्रवर्तताम् इत्याकारकत्वं प्रमाणान्तरेण अवधारणीयम्। स्वविषयकज्ञानजन्येत्यादि संसर्गविशेषः सोऽपि अत्र प्रमाणान्तरेण अवधारणीयः इत्येवम् अभिप्रायः। विशेषलाभः पूर्ववत् तत्तत् समभिव्याहारवशादिति यावत्। तत्तत् समभिव्याहारः धातुः आख्यातम् इत्येतत् समभिव्याहारवशात् तत्तद्धात्वर्थविषयक तस्मिन् धात्वर्थे प्रवर्ततामित्याद्याकारसम्बन्धः वक्तुं शक्यते। इत्येवम् अभिप्रायः। इच्छायाः वेदे असम्भवादाः वेदे तु अलौकिकप्रेरणायां, यतोहि तत्र ईश्वरस्य इदं न स्वीक्रियते इत्यादि, अतः ईश्वरे तु इच्छा स्वीक्रियते चेदपि वक्तृत्वं न स्वीक्रियते, अतः तत्र तथा अस्ति इति कृत्वा अलौकिकप्रेरणा भवतु। लक्षणा साम्प्रतिकी लक्षण, निरूढलक्षणा नास्ति, साम्प्रतिके एव लक्षण। अन्यत् सर्वं यागेयं प्रवर्ततामित्याकारकव्यापारलाभः संसर्गविशेषश्चेति। वस्तुतः विशेषलाभः पूर्ववदित्यनेनैव एतद् वक्तुं शक्यते। अन्यत् सर्वं पूर्ववदित्यनेन पुनः द्विरुक्तिः स्यात्। ग्रन्थकारः पूर्वमेव विशेषलाभः पूर्ववदित्युक्तवान्। विशेषलाभो नाम इच्छाविशेषलाभः नाम आकारादिलाभः, संसर्गविशेषलाभः पूर्ववद् इति यदुक्तं तदुत्तरकाले अन्यत् सर्वं पूर्ववद् इत्यपि पुनः वदति। अतः अनयोः विषयभेदः सम्पादनीयः, अन्यथा द्विरुक्तिः स्यात्। विशेषलाभः पूर्ववदित्यत्र इच्छाविशेषलाभः, आकारविशेषलाभः, संसर्गविशेषलाभः इत्यादि भवतु। अन्यत् सर्वं पूर्ववदित्यस्मिन् स्थले अस्यैव इच्छात्वस्य शकितावच्छेदकत्वम् इत्यादि यद्वर्तते तत् स्वीकृत्यापि वक्तुं शक्यते। शकितावच्छेदकत्वम् इदानीम् उक्तमेव, क्षन्तव्यः। प्रवृत्तिप्रयोजकतावच्छेदकत्वम्, अनन्तरं अनन्तरम् अपरः अंशः यः निरूपितः आसीत् किमिति चेत् तात्पर्यज्ञानं कारणमित्येवं लक्षणादिजन्य तादृशशाब्दबोधस्थले तात्पर्यज्ञानं कारणमित्येदुक्तं, तस्मिन्नपि स्थले इच्छात्वं स्वीकृत्यापि तादृशशाब्दबोधकारणतावच्छेदकत्वं वक्तुं शक्यते इत्येषः अंशः सः पूर्वद्रष्टव्यः इत्यपि अत्र वक्तुं शक्यते। अन्यथा द्विरुक्तिः सम्पादिता भवति। यद्यपि अत्र उक्तं यागेयं प्रवर्ततामिति, तत् पूर्वमपि उक्तम् अयमत्र प्रवर्ततामित्येवं विशेषलाभः, अन्यथा द्विरुक्तिः स्यात्। अस्तु, इत्याकारकव्यापारलाभः
संसर्गविशेषश्चेत्यर्थः। अत्रापि मते इच्छायाः अलौकिकप्रेरणायाश्च न प्रवृत्तिकारणत्वम् अपि तु तत् प्रयोजकत्वमेव इति न कश्चित् दोषः इति पूर्ववत् अयमपि अंशः प्रयोजकत्वम् इत्येवं यदुक्तं तदपि अत्र द्रष्टुं शक्यते। इयं या इच्छा इयं वस्तुतः प्रवृत्त्यस्य इच्छा नास्ति, अतु प्रयोजकस्य इच्छा अस्ति। अलौकिकप्रेरणा तु स्पष्टमेव वेदे शब्दवृत्तिधर्मः अथवा ईश्वरनिष्ठा वा स्यात्। ईश्वरनिष्ठा इति मास्तु, यतोहि लक्षणा इत्युक्तं, तस्मात् ईश्वरनिष्ठा इति वक्तुं न शक्यते। अलौकिकः धर्मः इत्येव वक्तव्यं भवति। मया आरम्भे ईश्वरनिष्ठा अलौकिकप्रेरणा इत्यनेन ईश्वरनिष्ठापि स्वीकर्तुं शक्यते इति, तथा सति लक्षण इति न भवति। अयमंशः मया दुष्टः अंशः उक्तः। लक्षण इति वक्तुं न शक्यते। अलौकिकप्रेरणायां लक्षणा नाम ईश्वरीय इच्छा इति यदि स्वीक्रियेत सोऽपि शक्यार्थ एव, इच्छात्वाश्रय एव अस्ति इत्येवं स्यात्। अतः तत्र अलौकिकप्रेरणा इत्यनेन अलौकिकधर्मः एव अभिप्रेतः, तस्मादेव लक्षण इत्यपि वक्तुं शक्यते। अस्तु, एतेषाञ्च प्रयोजकत्वं यत्पूर्वं निरूपितं तदत्रापि स्वीक्रियते। प्रवृत्तिकारणत्वं न, अपि तु प्रवृत्तिप्रयोजकत्वमेव। अयमंशोऽपि अन्यत् सर्वं पूर्ववदित्यनेन अंशेन स्वीकर्तुं शक्यते। अत्र तु सङ्ग्रहश्लोकम् इच्छाया शब्दनिष्ठत्वं शब्दो द्रव्यं हि नोमते ईश्वरो वौपनिषदः इच्छायाः आश्रयो भवेत्। इच्छाया शब्दनिष्ठत्वं शब्दो द्रव्यं हि नोमते द्वितीयपक्षे विषयिता विशेषस्य इच्छात्वव्याप्यत्वमेव इत्येवम् आग्रहः यद्यस्ति, तर्हि अलौकिकप्रेरणायाः इच्छात्वं स्वीकुर्मः इति यदुक्तं तत् तस्मिन् पक्षे उच्यते। इच्छा तत्रापि शब्दनिष्ठत्वम् इत्यपि स्वीकृतम्। इच्छाया शब्दनिष्ठत्वम् अलौकिकः धर्मः इच्छारूपः शब्दनिष्ठत्वं स्वीक्रियते। गुणे गुणः नाङ्गीक्रियते, न शब्दः द्रव्यं हि नोमते, अस्माकं मते शब्दः द्रव्यं न ईश्वर तादृश इच्छात्वस्य आत्मनिष्ठत्वमेव इति यदि आग्रहः, तर्हि ईश्वरमप्यङ्गीकृत्य इत्यादि पङ्क्तिरस्ति तत्र। ईश्वरो वा औपनिषदः, उपनिषदि उक्तः यः ईश्वरः, ईश्वरो वा औपनिषदः उपनिषत् प्रमाणगम्यः ईश्वरः इच्छायाः आश्रयो भवेत् अथवा वा इत्यस्ति। इत्येवं द्वितीये पक्षे तत्र निरूपणं कृतं। द्वितीये पक्षे क्षन्तव्यः, तृतीये पक्षे विषयिताविशेषः एतद्वर्तते। शक्यतावच्छेदिका अस्ति। तस्याः इच्छायाः इच्छात्वव्याप्यत्वाग्रहः पक्षे इच्छायाः शब्दनिष्ठत्वं शब्दो द्रव्यं हि नोमते इत्येव। इच्छात्वस्य आत्मनिष्ठत्वव्याप्यत्वे यदि आग्रहः ईश्वरो औपनिषदः इच्छायाः आश्रयो भवेदित्येवम् अंशः तत्र निरूपितः। इदानीं चतुर्थः पक्षः वस्तुतस्तु इति पक्षः इच्छा अलौकिकधर्मश्च लिङ्गर्थः पृथगेव तु इति युक्तं वा, पृथगेव युक्तम्। अत्र इच्छा एञ्च अलौकिकधर्मः पृथगेव अर्थः। तत्र पृथगेव अर्थो नाम शक्तिद्वयमिति न, अपि तु लक्षणयापि। वृत्त्या इच्छा अर्थः, अलौकिकधर्मः लक्षणे अर्थः, पृथक् पृथगेव। पृथक् इत्यनेन किं द्योत्यते, अनुगमः मास्तु। पूर्वं तावदत्र अनुगमः सम्पादितः आसीत्। सर्वेष्वपि पक्षेषु पूर्वम् अनुगमः अस्माभिः सम्पादितः आसीत्। अनुगमो नाम कः अभिप्रेतः, लोकवेदसाधारण्येन शक्यतावच्छेदकमेकमेव भवति। अतिप्रसक्तं व्यापारत्वं वा अनतिप्रसक्तं व्यापारत्वं वा विषयिताविशेषः इत्येवं लोकवेदसाधारण्येन एका एव शक्तिः इत्येवम् एका एव वृत्तिः इति भवति। अतः सा वृत्तिः शक्त्यात्मिका एव आसीत्, एका एव शक्तिः इत्येवं निरूपणं पूर्वं कृतम्। इदानीं तस्य अपेक्षा नास्ति इत्येवम्। इच्छा अलौकिकधर्मश्च लिङ्गर्थः सत्यं, परन्तु पृथगेव एकशक्यतावच्छेदकाक्रान्ततया इच्छा अलौकिकधर्मः द्वयमपि लिङ्गर्थः इति मास्तु। पृथगेव वा भवतु, श्रमः नास्ति। युक्तं वा पृथगेव लिङ्गर्थः इत्यपि युक्तं वा भवति, अयं वा पक्षः युक्तः इत्येवम्।
इच्छा अलौकिकधर्मश्च लिङ्गर्थः पृथगेव तु एतद्वा स्वीकर्तुं शक्यते न तु तद्युक्तं परेषां मतमेव नः परेषां मतं न तद्युक्तं तद्यत् परेषां मतम् इष्टसाधनत्वमित्येतत् परेषां मतं तन्न युक्तं नः अस्माकं कृते परेषां मतम् यदस्ति तन्न तु इत्येव तु इति वैलक्षण्यप्रतिपादनार्थं यत्किञ्चिदेतेषु पक्षेषु यं कञ्चन पक्षं वयं स्वीकर्तुं प्रभवामः परन्तु परमतं न स्वीकुर्मः इच्छाया शब्दनिष्ठत्वं स्वीक्रियते शब्दः द्रव्यमस्ति श्रमः नास्ति ईश्वरः अङ्गीकार्यो वा अङ्गीक्रियते यतोहि उपनिषत् प्रमाणमस्ति तद्वा स्वीकुर्मः स्तु अनुगमः न भवति वा मास्तु अनुगमः इच्छायां शक्तिः अलौकिकधर्मे लक्षण पृथगेव लिङ्गर्थः इत्यपि भवतु श्रमः नास्ति लक्षणमपि स्वीकुर्मः तत् सर्वम् उपपादयितुं शक्यते परन्तु भवदुक्तम् इष्टसाधनत्वम् इत्यादि अर्थः अस्माभिर्न स्वीक्रियते तद् परेषां मतं तद्यत् परेषां मतं न तु युक्तं नः अस्माकं कृते इत्येवम् अत्र सङ्गः श्लोकः निरूपितः इत्येवं विधिस्थले शक्यतावच्छेदकं किम् इत्यत्र मतचतुष्टयमस्माभिः दृष्टमस्ति तदुत्तरकाले निषेधस्थले वाक्यार्थः कथं भवति तत्र च प्रथमतः नैयायिकानां मते कथमस्ति तत्र दूषणं किम् इत्येवं रीत्या विचारः अग्रे भवति तदग्रिमकक्षायां पश्यामः नमस्कारः